ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् 14 पाठे तत्र मुचो कर्मकस्य इति सूत्रस्य उपधागुणाभावपक्षीयं रूपं मुमुक्षते इति अस्माभिः पठितम्। उपधागुणः इति न गुणाभावपक्षीयं रूपं यद् तत्र विगतपाठे आरब्धमासीत् तस्य सर्वाणि रूपाणि तत्र साधितानि। किञ्च अकर्मकस्य किम् इति तत्र उक्तं मुमुक्षति वत्सङ्कृष्णः इति। अत्र तु गुणः न भवति सर्वात्मनः इति, यतोहि सकर्मकत्वम् अत्र वर्तते इति। ततः निवृद्भ्यश्चतुर्भ्यः इति पठिता व्यवस्था स्मारिता इण्निषेधव्यवस्था। अत्र विवृत्सति इति उदाहरणं पठितं। तङि तु परन्तु परस्मैपदे एव अयं निषेधः, तङि तु विवर्तिषते इति भवति इति तत्र अस्माभिः पठितं। ततः तत्र अग्रे सेसिचि चितृतनृतः इत्यादि सूत्रमपि स्मारितं। तत्र विकल्पेन इट् भवति। अस्मिन् सूत्रे नृत इति धातोः अपि पाठः कृतः वर्तते इति कृत्वा तत्र विकल्पेन इडागमः भवति सनिपरतः। अतः इटः पक्षे निनर्तिषति, इडभावपक्षे निनृत्सति इति तत्र उदाहरणम् अस्माभिः दृष्टं। नाम सर्वेषु लकारेषु रूपाणि चापि उक्तानि। ततः तत्र इट् सनि वा इति सूत्रम् अग्रिमम् अस्माभिः पठितम्। इदं च सूत्रं पठ्यमानम् अपि अस्ति। सूत्रस्य तत्र अर्थः दृष्टः। वृङ् वृङ्भ्यां रुदन्ताच्च सनः इड्वा स्यात् इति अस्य सूत्रस्य अस्माभिः अर्थः दृष्टः। ततः तत्र रुदन्तः धातुः आदौ स्वीकृतः। तस्य इटः पक्षे तितरिषति, इडभावपक्षे तत्र तितीर्षति इति। तत्र इटः दीर्घपक्षे च तितरीषति इत्यपि एकं रूपम् अस्माभिः पठितं। समीचीनं। ततः तत्र वृञ् धातोः रूपाणि अस्माभिः इटः पक्षे उच्यमानानि सन्ति। तत्र इटः ह्रस्वपक्षे उच्यमानानि सन्ति। इटः तत्र दीर्घपक्षे तु वयं रूपाणि वक्ष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तितरिषति तितरीषति तृधातोः सनिलटिवृतो वा इति दीर्घः इडभावे त्वाः तितीर्षति इति। इको झल् इति कित्वात् गुणाभावे तृ इत्यस्य ऋकारस्य इत्वे रपरत्वे हलि च इति दीर्घ इति भावः। विवरिषतीति वृङ् धातोः इति वृतो वा इति दीर्घविकल्पः इति कथयति इति तत्र उक्तम्। एतावान् विशेषः अस्माकं क्रमे गते पाठे प्रवृत्तः। अयञ्च 14 पाठः सनादिप्रकरणस्य प्रवृत्तः। अधुना अस्मत्क्रमे सन् प्रकरणस्यास्य
सनादिप्रकरणस्य इति न वक्तव्यं, सन् प्रकरणस्य अस्ति। सन् प्रकरणस्य अस्माकं क्रमे तत्र 15 पाठः अग्रे आरब्धो भवति इति। तत्र विवरिष इति पुलिङ् धातोः सन्नि परतः नाम उभयपदित्वेन लट आरभ्य लङ्लकारं यावत् अस्माभिः रूपाणि उक्तानि, अग्रे अधुना रूपाणि वक्तव्यानि सन्ति। लिङि, विधिलिङि, तत्र आत्मनेपदपक्षे विवरिषेत विवरिषेयातां नैव, आदौ तत्र परस्मैपदपक्षे एव वदामः। विवरिषेत् विवरिषेतां विवरिषेयुः, विवरिषेः विवरिषेतं विवरिषेत, विवरिषेयं विवरिषेव विवरिषेम। आत्मनेपदपक्षे विवरिषेत विवरिषेयातां विवरिषेरन्, विवरिषेथाः विवरिषेयाथां विवरिषेध्वं, विवरिषेय विवरिषेवहि विवरिषेमहि। आशीर्लिङ्गि परस्मैपदपक्षे विवरिष्यात् विवरिष्यास्तां विवरिष्यासुः, विवरिष्याः विवरिष्यास्तं विवरिष्यास्ता, विवरिष्यासं विवरिष्यास्व विवरिष्यास्म। ततः आत्मनेपदपक्षे विवरिषीषीष्ट विवरिषीषीयास्तां विवरिषीषीरन्, विवरिषीषीष्ठाः विवरिषीषीयास्थां विवरिषीषीध्वं, विवरिषीषीय विवरिषीषीवहि विवरिषीषीमहि। ततः लृङि परस्मैपदपक्षे अविवरिषीत् अविवरिशिष्टाम् अविवरिशिशुः, अविवरिषीः अविवरिशिष्टम् अविवरिशिष्ट, अविवरिशिषम् अविवरिशिष्व अविवरिशिष्म इति लुङि परस्मैपदपक्षे। आत्मनेपदपक्षे अविवरिशिष्ट अविवरिशिषाताम् अविवरिशिषत, अविवरिशिष्ठाः अविवरिशिषाथाम् अविवरिशिध्वम्, अविवरिशिषि अविवरिशिष्वहि अविवरिशिष्महि। ततः लृङि परस्मैपदपक्षे अविवरिशिष्यत् अविवरिशिष्यताम् अविवरिशिष्यन्, अविवरिशिष्यः अविवरिशिष्यतम् अविवरिशिष्यत अविवरिशिष्यम् अविवरिशिष्याव अविवरिशिष्याम। आत्मनेपदपक्षे अविवरिशिष्यत अविवरिशिष्येताम् अविवरिशिष्यन्त, अविवरिशिष्यथाः अविवरिशिष्येथाम् अविवरिशिष्यध्वम्, अविवरिशिष्ये अविवरिशिष्यावहि अविवरिशिष्यामहि। इमानि रूपाणि भवन्ति। ईटः दीर्घपक्षे तु नाम वृतो वा इत्यनेन तत्र लटि परस्मैपदपक्षे विवरीषीत् विवरीषति विवरीषतः विवरीषन्ति, विवरीषसि विवरीषथः विवरीषथ, विवरीषामि विवरीषावः विवरीषामः। आत्मनेपदपक्षे विवरीषते विवरीषेते विवरीषन्ते, विवरीषसे विवरीषेथे विवरीषध्वे, विवरीषे विवरीषावहे विवरीषामहे। लिटि परस्मैपदपक्षे विवरीषाञ्चकार विवरीषाञ्चक्रतुः विवरीषाञ्चक्रुः, विवरीषाञ्चकर्थ विवरीषाञ्चक्रतुः विवरीषाञ्चक्र, विवरीषाञ्चकार विवरीषाञ्चकृप विवरीषाञ्चकृम। समीचीनं। भूलिटि विवरीषां बभूव विवरीषां बभूवतुः विवरीषां बभूवुः, विवरीषां बभूविथ विवरीषां बभूवथुः विवरीषां बभूव, विवरीषां बभूव विवरीषां बभूविव विवरीषां बभूविम। असिलिटि विवरीषामास विवरीषामासतुः विवरीषामासुः, विवरीषामासिथ विवरीषामासथुः विवरीषामास, विवरीषामास विवरीषामासिव विवरीषामासिम। लुटि विवरीषिता विवरीषितारो विवरीषितारः विवरीषितासि विवरीषितास्थः विवरीषितास्था, विवरीषितास्मि विवरीषितास्वः विवरीषितास्मः इति परस्मैपदपक्षे। आत्मनेपदपक्षे विवरीषिता विवरीषितारो विवरीषितारः विवरीषितासे विवरीषितासाथे विवरीषिताद्वे, विवरीषिताहे विवरीषितास्वहे विवरीषितास्महे। लृटि परस्मैपदपक्षे विवरीषिष्यति विवरीषिष्यतः विवरीषिष्यन्ति, विवरीषिष्यसि विवरीषिष्यथः विवरीषिष्यथ, विवरीषिष्यामि विवरीषिष्यावः विवरीषिष्यामः। आत्मनेपदपक्षे विवरीषिष्यते विवरीषिष्येते विवरीषिष्यन्ते, विवरीषिष्यसे विवरीषिष्येथे विवरीषिष्यध्वे,
विवरीशिष्ये विवरीशिष्यावहे विवरीशिष्यामहे। ततः लोटि परस्मैपदपक्षे विव्रीषतु विव्रीषतात् विव्रीषतां विव्रीषन्तु विव्रीषस्व विव्रीषतात् क्षन्तव्यः विव्रीष विव्रीषतात् विव्रीषतं विव्रीषता विवरीषाणि विवरीषाव विवरीषाम। आत्मनेपदपक्षे विवरीषतां विवरीषयतां विवरीषन्तां विवरीषस्व विवरीषयथां विवरीषध्वं विवरीषै विवरीषावहै विवरीषामहै। लङि परस्मैपदपक्षे अविवरीषत् अविवरीषताम् अविवरीषन् अविवरीषः अविवरीषतम् अविवरीषत अविवरीषम् अविवरीषाव अविवरीषाम। आत्मनेपदपक्षे अविवरीषत अविवरीषयताम् अविवरीषन्त अविवरीषथाः अविवरीषयथाम् अविवरीषध्वम् अविवरीषे अविवरीषावहे वहि अविवरीषामहि। विधिलिङ्गे परस्मैपदपक्षे विवरीषेत् विवरीषयतां विवरीषेयुः विवरीषेयः विवरीषेतं विवरीषेत विवरीषेयं विवरीषेव विवरीषेम। आत्मनेपदपक्षे विवरीषेत विवरीषेयातां विवरीषेरन् विवरीषेथाः विवरीषेयाथां विवरीषेध्वं विवरीषेय विवरीषेवहि विवरीषेमहि। आशीर्लिङ्गे परस्मैपदपक्षे विवरीष्यात् विवरीष्यास्तां विवरीष्यासुः विवरीष्याः विवरीष्यास्तं विवरीष्यास्त विवरीष्यासं विवरीष्यास्व विवरीष्यास्म। आत्मनेपदपक्षे विवरीषीष्ट विवरीषीषीयास्तां विवरीषीषीरन् विवरीषीष्ठाः विवरीषीषीयास्तां विवरीषीषीध्वं विवरीषीषीय विवरीषीषीवहि विवरीषीषीमहि। ततः लुङि परस्मैपदपक्षे अविवरीषीत् अविवरीषिष्टाम् अविवरीषिषुः अविवरीषीः अविवरीषिष्टम् अविवरीषिष्ट अविवरीषिषम् अविवरीषिष्व अविवरीषिष्म। आत्मनेपदपक्षे अविवरीषिष्ट अविवरीषिषाताम् अविवरीषिषत अविवरीषिष्ठाः अविवरीषिषाथाम् अविवरीषिध्वम् अविवरीषिषि अविवरीषिष्वहि अविवरीषिष्महि। ततः लृङि परस्मैपदपक्षे अविवरीषिष्यत नैव अविवरीषिष्यत् अविवरीषिष्यत् अविवरीषिष्यताम् अविवरीषिष्यन् अविवरीषिष्यः अविवरीषिष्यतम् अविवरीषिष्यत अविवरीषिष्यम् अविवरीषिष्याव अविवरीषिष्याम। आत्मनेपदपक्षे अविवरीषिष्यत अविवरीषिष्येताम् अविवरीषिष्यन्त अविवरीषिष्यथाः अविवरीषिष्येथाम् अविवरीषिष्यध्वम् अविवरीषिष्ये अविवरीषिष्यावहि अविवरीषिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः तत्र अग्रे व्याख्याता कथयति ईडाभावे त्वाः वूर्षतीति कथयति। तत्र उदोष्ठ्यपूर्वस्य इत्युक्ते अपरत्वे हलिसति दीर्घः इति कथयति। एवं खलु तत्र वृ स उदोष्ठपूर्वस्य इत्यनेन ऋवर्णस्य स्थाने तत्र उत्तमं भवति रपरस्सन् वुर्स वुर्स हलादिशेषः जातः। तदनन्तरं हलि च वूर्स षत्वं वुवूर्ष एवं खलु। अत्र यद्यपि वूर्षति इति मूले रूपम् उक्तमस्ति परन्तु आत्मनेपदपक्षे अपि रूपं भवति उभयथापि वदामः। लटि परस्मैपदपक्षे वूर्षति वूर्षतः वूर्षन्ति वूर्षसि वूर्षथः वूर्षथ वूर्षामि वूर्षावः वूर्षामः। आत्मनेपदपक्षे वूर्षते वूर्षेते वूर्षन्ते वूर्षसे वूर्षेथे वूर्षध्वे वूर्षे वूर्षावहे वूर्षामहे। ततः लिटि परस्मैपदपक्षे वूर्षाञ्चकार वूर्षाञ्चक्रतुः वूर्षाञ्चक्रुः वूर्षाञ्चकर्थ वूर्षाञ्चक्रतुः वूर्षाञ्चक्र वूर्षाञ्चकार वूर्षाञ्चकर वूर्षाञ्चकृप वूर्षाञ्चकृम। भुविलिटि वूर्षां बभूव वूर्षां बभूविव वूर्षां बभूवतुः वूर्षां बभूवुः
बुभूर्षां बभूविथ बुभूर्षां बभूवत्थुः बुभूर्षां बभूव बुभूर्षां बभूव बुभूर्षां बभूविव बुभूर्षां बभूविम असिडिटी बुभूर्षामासा बुभूर्षामासतुः बुभूर्षामासुः बुभूर्षामासिथ बुभूर्षामासत्थुः बुभूर्षामासा बुभूर्षामासा बुभूर्षामासिव बुभूर्षामासिम। ततः आत्मनेपदपक्षे बुभूर्षाञ्चक्रे बुभूर्षाञ्चक्राते बुभूर्षाञ्चक्रिरे बुभूर्षाञ्चक्रिषे बुभूर्षाञ्चक्राथे बुभूर्षाञ्चक्रिड्वे बुभूर्षाञ्चक्रे बुभूर्षाञ्चक्रिवहे बुभूर्षाञ्चक्रिमहे। ततः लुटिपरस्मैपदपक्षे बुभूर्षिता बुभूर्षितारौ बुभूर्षितारः बुभूर्षितासि बुभूर्षितास्थः बुभूर्षितास्था बुभूर्षितास्मि बुभूर्षितास्वः बुभूर्षितास्मः। आत्मनेपदपक्षे बुभूर्षिता बुभूर्षितारौ बुभूर्षितारः बुभूर्षितासे बुभूर्षितासाथे बुभूर्षिताध्वे बुभूर्षिताहे बुभूर्षितास्वहे बुभूर्षितास्महे। लृटिपरस्मैपदपक्षे बुभूर्षिष्यति बुभूर्षिष्यतः बुभूर्षिष्यन्ति बुभूर्षिष्यसि बुभूर्षिष्यथः बुभूर्षिष्यथः बुभूर्षिष्यामि बुभूर्षिष्यावः बुभूर्षिष्यामः। आत्मनेपदपक्षे बुभूर्षिष्यते बुभूर्षिष्येते बुभूर्षिष्यन्ते बुभूर्षिष्यसे बुभूर्षिष्येथे बुभूर्षिष्यध्वे बुभूर्षिष्ये बुभूर्षिष्यावहे बुभूर्षिष्यामहे। लोटिपरस्मैपदपक्षे बुभूर्षतु बुभूर्षतात् बुभूर्षतां बुभूर्षन्तु बुभूर्ष बुभूर्षतात् बुभूर्षतं बुभूर्षता बुभूर्षाणि बुभूर्षाव बुभूर्षाम। आत्मनेपदपक्षे बुभूर्षतां बुभूर्षेतां बुभूर्षन्तां बुभूर्षस्व बुभूर्षेथां बुभूर्षध्वं बुभूर्षै बुभूर्षावहै बुभूर्षामहि। ततः लङिपरस्मैपदपक्षे अबुभूर्षत् अबुभूर्षताम् अबुभूर्षन् अबुभूर्षः अबुभूर्षतम् अबुभूर्षत अबुभूर्षम् अबुभूर्षाव अबुभूर्षाम। आत्मनेपदपक्षे अबुभूर्षता अबुभूर्षेताम् अबुभूर्षन्ता अबुभूर्षथाः अबुभूर्षेथाम् अबुभूर्षध्वम् अबुभूर्षे अबुभूर्षावहि अबुभूर्षामहि। विधिलिङ्गिपरस्मैपदपक्षे बुभूर्षेत् बुभूर्षेतां बुभूर्षेयुः बुभूर्षेः बुभूर्षेतं बुभूर्षेत बुभूर्षेयं बुभूर्षेव बुभूर्षेम। आत्मनेपदपक्षे बुभूर्षेता बुभूर्षेयातां बुभूर्षेरन् बुभूर्षेथाः बुभूर्षेयाथां बुभूर्षेध्वं बुभूर्षेय बुभूर्षेवहि बुभूर्षेमहि। आशीलिङ्गिपरस्मैपदपक्षे बुभूर्ष्यात् बुभूर्ष्यास्तां बुभूर्ष्यासुः बुभूर्ष्याः बुभूर्ष्यास्तं बुभूर्ष्यास्ता बुभूर्ष्यासं बुभूर्ष्यास्व बुभूर्ष्यास्म। आत्मनेपदपक्षे बुभूर्षिषीष्ट बुभूर्षिषीयास्तां बुभूर्षिषीरन् बुभूर्षिषीष्ठाः बुभूर्षिषीयास्थां बुभूर्षिषीध्वं बुभूर्षिषीय बुभूर्षिषीवहि बुभूर्षिषीमहि। ततः लुङिपरस्मैपदपक्षे अबुभूर्षीत् अबुभूर्षिष्टाम् अबुभूर्षिषुः अबुभूर्षीः अबुभूर्षिष्टम् अबुभूर्षिष्ट अबुभूर्षिष्यम् अबुभूर्षिष्व अबुभूर्षिष्म। आत्मनेपदपक्षे अबुभूर्षिष्टा अबुभूर्षिषाताम् अबुभूर्षिषता अबुभूर्षिष्ठाः अबुभूर्षिषाथाम् अबुभूर्षिध्वम् अबुभूर्षिषि अबुभूर्षिष्वहि अबुभूर्षिष्महि। लृङिपरस्मैपदपक्षे अबुभूर्षिष्यत् अबुभूर्षिष्यताम् अबुभूर्षिष्यन् अबुभूर्षिष्यः अबुभूर्षिष्यतम् अबुभूर्षिष्यत अबुभूर्षिष्यम् अबुभूर्षिष्याव अबुभूर्षिष्याम। आत्मनेपदपक्षे अबुभूर्षिष्यता अबुभूर्षिष्येताम् अबुभूर्षिष्यन्त अबुभूर्षिष्यथाः अबुभूर्षिष्येथाम् अबुभूर्षिष्यध्वम् अबुभूर्षिष्ये अबुभूर्षिष्यावहि अबुभूर्षिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे व्याख्याता कथयति बुभूर्षते इति ङित्वात् आत्मनेपदं मूले उक्तं खलु व्रिङ् बुभूर्षते विवर्षते इत्यस्ति। बुभूर्षति इडभावपक्षे रूपम् उक्तवान् अस्ति। यथा अधुना रूपं साधितं तद्वदेव वर्तते। अत्र धातुभेदः अस्ति। पूर्वं वृङ् इति धातुः आसीत्, अधुना वृङ् इति धातुः अस्ति, तावदेव। एवं खलु? आम्। अत्र इटः पक्षे अपि आत्मनेपदत्वमेव भविष्यति इति कश्चन विशेषः वर्तते। एवं खलु? अतः इटः पक्षे अत्र रूपाणि वदामः, अन्यानि रूपाणि तु इदानीमेव उक्तानि बुभूर्षते इति वदेव। आम्। लटि
विवरिषते विवरिषेते विवरिषन्ते विवरिषसे विवरिषेथे विवरिषद्वे विवरिषे विवरिषावहे विवरिषामहे लिटि विवरिषाञ्चक्रे विवरिषाञ्चक्राते विवरिषाञ्चक्रिरे विवरिषाञ्चक्रिषे विवरिषाञ्चक्राथे विवरिषाञ्चक्रिड्वे विवरिषाञ्चक्रे विवरिषाञ्चक्रिवहे विवरिषाञ्चक्रिमहे भूलिटि विवरिषां बभूव विवरिषां बभूवतुः विवरिषां बभूवुः विवरिषां बभूविध विवरिषां बभूवथुः विवरिषां बभूव विवरिषां बभूव विवरिषां बभूविव विवरिषां बभूविम असिलिटि विवरिषामासा विवरिषामासतुः विवरिषामासुः विवरिषामासिथ विवरिषामासथुः विवरिषामासा विवरिषामासा विवरिषामासिव विवरिषामासिम लुटि विवरिषिता विवरिषितारौ विवरिषितारः विवरिषितासे विवरिषितासाथे विवरिषिताद्वे विवरिषिताहे विवरिषितास्वहे विवरिषितास्महे लृटि विवरिशिष्यते विवरिशिष्येते विवरिशिष्यन्ते विवरिशिष्यसे विवरिशिष्येथे विवरिशिष्यद्वे विवरिशिष्ये विवरिशिष्यावहे विवरिशिष्यामहे लोटि विवरिषतां विवरिषतां विवरिषेतां विवरिषन्तां विवरिषस्व विवरिषेथां विवरिषध्वं विवरिषै विवरिषावहै विवरिषामहै लङि अविवरिषता अविवरिषेताम् अविवरिषन्ता अविवरिषथाः अविवरिषेथाम् अविवरिषध्वम् अविवरिषे अविवरिषावहि अविवरिषामहि एवं खलु इति लङि रूपाणि अधुना विधिलिङ्गे वदामः विवरिषेता विवरिषेयातां विवरिषेरन् विवरिषेथाः विवरिषेयाथां विवरिषेध्वं विवरिषेया विवरिषेवहि विवरिषेमहि ततः लुङि विवरिषीषीष्टा विवरिषीषीयास्तां विवरिषीषीरन् विवरिषीषीष्ठाः विवरिषीषीयास्थां विवरिषीषीढ्वं विवरिषीषीय विवरिषीषीवहि विवरिषीषीमहि लुङि आशीलिङ्गयुक्तानि लुङि अविवरिशिष्टा अविवरिशिषाताम् अविवरिशिषत अविवरिशिष्ठाः अविवरिशिषाथाम् अविवरिषिढ्वम् अविवरिशिषि अविवरिशिष्वहि अविवरिशिष्महि लृङि अविवरिशिष्यत अविवरिशिष्येताम् अविवरिशिष्यन्त अविवरिशिष्यथाः अविवरिशिष्येथाम् अविवरिशिष्यध्वम् अविवरिशिष्ये अविवरिशिष्यावहि अविवरिशिष्यामहि इति इमानि रूपाणि अत्र भवन्ति समीचीनम् ऊर्षे इत्यस्य तु प्रक्रिया पूर्वदेव अस्ति रूपाणि च पूर्वदेव भवन्ति इति उक्तमेव अस्तु अग्रे इट् सनिवा इत्यस्यैव खलु अयं विशेषः प्रचलति तत्र दुद्धूर्षति इत्यपि अस्ति खलु तत्र कथयति आम् रुदन्तस्य एव इदमपि उदाहरणं भवति भ्वादिगणे ध्रु कौटिल्य इति धातुः पठितः खलु तत्र प्रकृतसूत्रस्य काचित् उपादेयता अस्ति वा पश्यामः कथयति दुद्धूर्षति कथयति ध्रु कौटिल्ये अध्यनगमांसने इति दीर्घः उदोष्टपूर्वस्य इति उत्वे एवं खलु नाम ध्रु स उदोष्टपूर्व नाम अध्यनगमाम् इत्यनेन दीर्घस्य ध्रु स उदोष्टपूर्वस्य इत्यनेन उत्वे रपरत्वे धुर् स धुर् स धुधुर् स हलिच धुधूर् स यद्यपि हलिच इति पूर्वमेव कर्तुं शक्यते धुद्धूर् स अभ्यासकार्यं दुद्धूर् स दुद्धूर्ष इति धातुः भवति इट् सनिवा इत्यनेन अस्य सम्बन्धः नास्ति खलु अयं तु तत्र पृथक्तया धातोः विचारः अत्र उच्यमानः वर्तते अस्तु दुद्धूर्षति इति एकः प्रयोगः दत्तः अस्ति अस्य अन्यानि रूपाणि अत्र कथयामः लटि दुद्धूर्षति दुद्धूर्षतः दुद्धूर्षन्ति दुद्धूर्षसि दुद्धूर्षथः दुद्धूर्षथ दुद्धूर्षामि दुद्धूर्षावः दुद्धूर्षामः लिटि दुद्धूर्षाञ्चकार दुद्धूर्षाञ्चक्रतुः दुद्धूर्षान् चक्र
दुद्धूर्षान् चकर्थ दुद्धूर्षान् चक्रतुः दुद्धूर्षान् पुनः वदामि प्रथमपुरुषे दुद्धूर्षान् चकार दुद्धूर्षान् चक्रतुः दुद्धूर्षान् चक्रुः दुद्धूर्षान् चकर्थ दुद्धूर्षान् चक्रतुः दुद्धूर्षान् चक्र दुद्धूर्षान् चकार दुद्धूर्षान् चकर दुद्धूर्षान् चक्रुव दुद्धूर्षान् चक्रिम भुविरिटि दुद्धूर्षां बभूव दुद्धूर्षां बभूवत्तुः दुद्धूर्षां बभूवुः दुद्धूर्षां बभूविथ दुद्धूर्षां बभूवथुः दुद्धूर्षां बभूवः दुद्धूर्षां बभूव दुद्धूर्षां बभूविव दुद्धूर्षां बभूविम असिलिटि दुद्धूर्षामासा दुद्धूर्षामासतुः दुद्धूर्षामासुः दुद्धूर्षामासिथ दुद्धूर्षामासत्थुः दुद्धूर्षामासा दुद्धूर्षामासा दुद्धूर्षामासिव दुद्धूर्षामासिम लुटि दुद्धूर्षिता दुद्धूर्षितारौ दुद्धूर्षितारः दुद्धूर्षितासि दुद्धूर्षितास्थः दुद्धूर्षितास्था दुद्धूर्षितास्मिन् दुद्धूर्षितास्वः दुद्धूर्षितास्मः लृटि दुद्धूर्षिष्यति दुद्धूर्षिष्यतः दुद्धूर्षिष्यन्ति दुद्धूर्षिष्यसि दुद्धूर्षिष्यथः दुद्धूर्षिष्यथः दुद्धूर्षिष्यामि दुद्धूर्षिष्यावः दुद्धूर्षिष्यामः लोटि दुद्धूर्षतु दुद्धूर्षतात् दुद्धूर्षतं दुद्धूर्षतां दुद्धूर्षन्तु दुद्धूर्ष दुद्धूर्षतात् दुद्धूर्षतं दुद्धूर्षत्ता दुद्धूर्षाणि दुद्धूर्षाव दुद्धूर्षाम ततः लङि अदुद्धूर्षत् अदुद्धूर्षताम् अदुद्धूर्षन् अदुद्धूर्षः अदुद्धूर्षतम् अदुद्धूर्षता अदुद्धूर्षम् अदुद्धूर्षाव अदुद्धूर्षाम वितृङि दुद्धूर्षेत् दुद्धूर्षयतां दुद्धूर्षेयुः दुद्धूर्षेः दुद्धूर्षयतं दुद्धूर्षेता दुद्धूर्षेयं दुद्धूर्षेव दुद्धूर्षेम आशिलिङि दुद्धूर्ष्यात् दुद्धूर्ष्यास्तां दुद्धूर्ष्यासुः दुद्धूर्ष्याः दुद्धूर्ष्यास्तं दुद्धूर्ष्यास्ता दुद्धूर्ष्यासं दुद्धूर्ष्यास्व दुद्धूर्ष्यास्म लुङि अदुद्धूर्षीत् अदुद्धूर्षिष्टाम् अदुद्धूर्षिषुः अदुद्धूर्षीः अदुद्धूर्षिष्टम् अदुद्धूर्षिष्टा अदुद्धूर्षिषम् अदुद्धूर्षिष्व अदुद्धूर्षिष्म लृङि अदुद्धूर्षिष्यत् अदुद्धूर्षिष्यताम् अदुद्धूर्षिष्यन् अदुद्धूर्षिष्यः अदुद्धूर्षिष्यतम् अदुद्धूर्षिष्यता अदुद्धूर्षिष्यम् अदुद्धूर्षिष्याव अदुद्धूर्षिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे स्मिङ् पुं रु अञ्जु अश् एतेषां धातूनां विषये तत्र इडागमव्यवस्था उच्यमाना वर्तते। नाम एतेभ्यः परतः सन्नियता भवति तदा इडागमः भवति तदर्थं सूत्रम् अग्रे पठ्यते। स्मिपों रञ्ज्वशां सनि इत्यस्ति। स्मिपों रञ्ज्वशाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। सनि इति तु सप्तमीविभक्तेः एकवचनान्तं पदम् अस्ति। तत्र व्याख्याता कथयति स्मि पुं रु अञ्जु अश येषां द्वन्द्वः एवं खलु इतरेतरयोगद्वन्द्वः अत्र भवति इति अर्थः। ऋकारस्य यणि रेफे रञ्ज्विति निर्देशः कस्य अञ्जु इत्येतस्य ऋ अञ्जु एवं रीत्या तत्र विग्रहः ज्ञेयः इति भावः। रेफे सति एवं रञ्ज्वशाम् इति श्रूयते इति भावः। इट् स्यादिति मूले सूत्रार्थः उक्तः खलु किं ऋ अञ्जु अश् एभ्यः न स्मि पुं ऋ अञ्जु अश् पञ्च सन्ति खलु एभ्यः सनः इड् वा स्यात् क्षन्तव्यः सनः इट् स्यात् इति उच्यते। कुतः इट् इत्यर्थः लभ्यते तद् व्याख्याता कथयति इडत्यर्दिव्ययतीनाम् इत्यतस्तदनुवृत्तेरिति भावः इति। सम्यक्
तत्र पूङ् धातोः विषये कथ्यते नैव पूङ् विषये न कथ्यते पूञः पूञपवने इति अस्ति खलु तत्र कथ्यते पूञस्तु पुपूषतीत्येव एवं खलु तत्र तु इडागमः न भवति परन्तु पूङ् इति पूङ् इति यः ङित् वर्तते धातुः तस्मादेव परतः सनः इडागमः भवति यः तु ङित् वर्तते तत्र तु इडागमः न भवति इति भावः अस्तु कुतः कथ्यते सनिग्रहगुहोश्च इति निषेधात् भवतु नाम अग्रे गच्छामः सिस्म येषते इति खलु अस्ति कः धातुः स्मिङ् इति धातुः वर्तते स्मिङ् ईषद्धसने इति अस्ति धातुः तत्र अयं धातुः अस्माभिः तत्र पूर्वं स्मिङ् एव ङित्वेन पठितः खलु वस्तुतः शोपदेशः भवति एषः धातुः तत्र धात्वादेः शस्सः इत्यनेन सूत्रेण सकारः भवति भ्वादिगणे अयं धातुः पठितः तस्य तत्र अस्माभिः स्मयते स्मयेते स्मयन्ते इत्यादीनि रूपाणि सुष्ठु साधितानि आसन् तर्हि प्रकृते सन् भवति स्मि स स्मेतुमिच्छति इति विग्रहे सति ततः अयं धातुः अनिड् वर्तते परन्तु स्मिङ् पूङ् रञ्जोषां सनि इत्यनेन सूत्रेण प्रकृते इडागमः जायते इडागमः अत्र भवति इति खलु अतः स्मि इस स्मि स्मि इस सिस्मि इस सिस्मिस सिस्मि इस जातं खलु तत्र व्याख्याता कथयति स्तौतिण्योरेव षण्यभ्यासात् इति नियमान् नशः नमशः षत्वम् अत्र न भवति सः नियमः तु अत्रैव प्रकरणे अन्ते पठिष्यते पूर्वं चर्चितः अस्ति अतः सिस्मि इस नाम अभ्यासात् उत्तरखण्डस्य षत्वं न इति भावः अयादेशः नाम गुणः भवति आदौ अभ्यासोत् नाम द्वित्वोत्तरखण्डस्य गुणः भवति सि स्मे इस पुनः वदामि सि स्मे इस अयादेशः सि स्मै इस सिस्मयिस षत्वं नाम सनः सकारस्य षत्वं तु भवत्येव सिस्मयिष इति सन्नन्तः धातुः भवति अयं ङित् अस्ति अतः ङित्वाद आत्मनेपदत्वमेव अत्र भवति अतः सिस्मयिषते इति आत्मनेपदे क्रियापदं श्रूयते तत्र लटि रूपाणि वदामः सिस्मयिषते सिस्मयिषयते सिस्मयिषन्ते सिस्मयिषसे सिस्मयिषयथे सिस्मयिषध्वे सिस्मयिषे सिस्मयिषावहे सिस्मयिषामहे लोटि क्षन्तव्य लिटि सिस्मयिषाञ्चक्रे सिस्मयिषाञ्चक्राते सिस्मयिषाञ्चक्रिरे सिस्मयिषाञ्चकृषे सिस्मयिषाञ्चक्राथे सिस्मयिषाञ्चकृड्भे सिस्मयिषाञ्चक्रे सिस्मयिषाञ्चकृवहे सिस्मयिषाञ्चकृमहे ततः भुविलिटि सिस्मयिषां बभूव सिस्मयिषां बभूवतुः सिस्मयिषां बभूवुः सिस्मयिषां बभूविथ सिस्मयिषां बभूवथुः सिस्मयिषां बभूव सिस्मयिषां बभूव सिस्मयिषां बभूविव सिस्मयिषां बभूविम असिलिटि सिस्मयिषामास सिस्मयिषामासतुः सिस्मयिषामासुः सिस्मयिषामास सिस्मयिषामासथुः सिस्मयिषामास सिस्मयिषामास सिस्मयिषामासिव सिस्मयिषामासिम लुटि सिस्मयिषिता सिस्मयिषितारौ सिस्मयिषितारः सिस्मयिषितासे सिस्मयिषितासाथे सिस्मयिषिताद्वे सिस्मयिषिताहे सिस्मयिषितास्वहे सिस्मयिषितास्महे लृटि
सिस्मयि शिष्यते, सिस्मयि शिष्यसे, सिस्मयि शिष्येथे। क्षन्तव्य सिस्मयि शिष्यते, सिस्मयि शिष्येते, सिस्मयि शिष्यन्ते, सिस्मयि शिष्यसे, सिस्मयि शिष्येथे, सिस्मयि शिष्यन्ते, सिस्मयि शिष्ये, सिस्मयि शिष्यावहे, सिस्मयि शिष्यामहे। लोटी। सिस्मयिषतां, सिस्मयिषयतां, सिस्मयिषन्तां, सिस्मयिषस्व, सिस्मयिषस् नैव, क्षन्तव्यः, अहमेव भ्रान्तः। नैव, सम्यगेव खलु, आत्मनेपदपक्षे एव रूपाणि भवन्ति खलु, सम्यक् उच्यमानानि सन्ति। पुनः वदामि लोटि। सिस्मयिषयतां नैव, सिस्मयिषतां, सिस्मयिषतां, सिस्मयिषयतां, सिस्मयिषन्तां, सिस्मयिषतं, सिस्मयिषत, सिस्मयिषै नैव, मध्यमपुरुषे पुनः वदामि। सिस्मयिषस्व, सिस्मयिषयथां, सिस्मयिषध्वं, सिस्मयिषै, सिस्मयिषावहै, सिस्मयिषामहै। इदानीं लङि रूपाणि वदामः। तत्र लङि असिस्मयिषता, असिस्मयिषेताम्, असिस्मयिषन्त, असिस्मयिषथाः, असिस्मयिषयथाम्, असिस्मयिषध्वम्, असिस्मयिषे, असिस्मयिषावहि, असिस्मयिषामहि। सम्यक्। विधिलिङि रूपाणि भवन्ति। सिस्मायिषयत, सिस्मायिषयतां, सिस्मायिषयत, सिस्मायिषेयातां, सिस्मायिषेरन्, सिस्मायिषेथाः, सिस्मायिषेयाथां, सिस्मायिषेध्वं, सिस्मायिषेय, सिस्मायिषेवहि, सिस्मायिषेमहि। आशीर्लिङि। सिस्मयिष्यात्, सिस्मयिष्यास्तां नैव, सिस्मयिषीष्ट, सिस्मयिषीयास्तां, सिस्मयिषीषीरन्, सिस्मयिषीषीष्ठाः, सिस्मयिषीषीयास्थां, सिस्मयिषीषीढ्वं, सिस्मयिषीषीय, सिस्मयिषीषीवहि, सिस्मयिषीषीमहि। लुङि। असिस्मयिशिष्ट, असिस्मयिषीया, पुनः वदामि। असिस्मयिशिष्ट, असिस्मयिशिष्ट, असिस्मयिशिषाताम्, अस्मयिशिषत, असिस्मयिशिष्ठाः, असिस्मयिशिषाथाम्, असिस्मयिषिड्वम्, असिस्मयिशिषि, असिस्मयिशिष्वहि, असिस्मयिशिष्महि। लृङि। असिस्मयिशिष्यत, असिस्मयिशिष्येताम्, असिस्मयिशिष्यन्त, असिस्मयिशिष्यथाः, असिस्मयिशिष्येथाम्, असिस्मयिशिष्यध्वम्, असिस्मयिशिष्ये, असिस्मयिशिष्यावहि, असिस्मयिशिष्यामहि। इति च इमानि अत्र रूपाणि भवन्ति। अग्रे पूङ् धातुः अस्ति। स्मिङ् धातोः रूपाणि उक्तानि। पूङ् अस्ति। पिप विशते, पिप विशते व्याख्याता पूङ् धातोः पू इत्यस्य द्वित्वे नाम पू पू स ओः पिञ्जपरिति इत्थुम् अभ्यासहरस्व पू पू स पिपू स इडागममपि भवति खलु पिपू इस वा न वा। ततः गुणः अवादेशः पिपो इस, पिपव इस, पिपविस इत्यत्र षत्वे सति पिपविस इत्यत्र षत्वे सति पिपविष इति पूङ् धातोः रूपं भवति। प्रकृते स्मिङ् पूङ् रञ्जोषांसनि इत्यनेन इडागमस्तु न विस्मर्तव्यः इति विशेषः। सम्यक्। तत्र
तत्र लटि पिपविशते पिपविशेते पिपविशन्ते पिपविशसे पिपविशेथे पिपविशध्वे पिपविषे पिपविषावहे पिपविषामहे लिटि पिपविषाञ्चक्रे पिपविषाञ्चक्राते पिपविषाञ्चक्रिरे पिपविषाञ्चकृषे पिपविषाञ्चक्राथे पिपविषाञ्चकृड्वे पिपविषाञ्चक्रे पिपविषाञ्चकृवहे पिपविषाञ्चकृमहे भुविलिटि पिपविषां बभूव पिपविषां बभूवतुः पिपविषां बभूवुः पिपविषां बभूविथ पिपविषां बभूवथुः पिपविषां बभूव पिपविषां बभूव पिपविषां बभूविव पिपविषां बभूमिम असिलिटि पिपविषामासा पिपविषामासतुः पिपविषामासुः पिपविषामासिथ पिपविषामासथुः पिपविषामासा पिपविषामासा पिपविषामासिव पिपविषामासिमा लुटि पिपविषिता पिपविषितारौ पिपविषितारः पिपविषितासि पिपविषितास्थः पिपविषितास्थः पिपविषितास्मि पिपविषितास्वः पिपविषितास्मः ततः क्षन्तव्यः आत्मनेपदे एव खलु रूपाणि तु पिपविषिता पिपविषितारौ पिपविषितारः पिपविषितासे पिपविषितासाथे पिपविषिताद्वे पिपविषिताहे पिपविषितास्वहे पिपविषितास्महे लृटि पिपविशिष्यते पिपविशिष्येते पिपविशिष्यन्ते पिपविशिष्यसे पिपविशिष्येथे पिपविशिध्वे पिपविशिष्ये पिपविशिष्यावहे पिपविशिष्यामहे लोटि पिपविशतां पिपविषेतां पिपविशन्तां पिपविषस्व पिपविषेथां पिपविशध्वं पिपविषयी पिपविषावहै पिपविषामहै लङि अपिपविशता अपिपविषयताम् अपिपविशन्त अपिपविशथाः अपिपविषेथाम् अपिपविषेध्वम् अपिपविषावहि अपिपविषामहि विधिनिङि पिपविषेता पिपविषेयातां पिपविषेरन् पिपविषेथाः पिपविषेयाथां पिपविषेध्वं पिपविषेय पिपविषेवहि पिपविषेमहि ततः आशितिङि पिपविशीष्ट पिपविशीयास्तां पिपविशीरन् पिपविशीष्ठाः पिपविशीशीयास्थां पिपविशीध्वं नैव पुनः वदामि पिपविशीशिष्ट पिपविशीशीयास्तां पिपविशीशीरन् पिपविशीशिष्ठाः पिपविशीशीयास्थां पिपविशीध्वं पिपविशीशीवहि पिपविशीषीमहि पिपविशीषीवहि पिपविशीषीमहि ततः लुङि अपिपविष्ट अपिपविषाताम् अपिपविषत अपिपविष्ठाः अपिपविषाथाम् विध्वं नैव अपिपविषध्वम् अपिपविषि अपिपविश्वहि अपिपविष्महि लृङ्लकारे अपिपविशिष्यता अपिपविशिष्येताम् अपिपविशिष्यन्त अपिपविशिष्यथाः अपिपविशिष्येथाम् अपिपविशिष्यध्वम् अपिपविशिष्ये अपिपविशिष्यावहि अपिपविशिष्यामहि इति अत्र रूपाणि भवन्ति सम्यक् इदानीम् अग्रे पश्यामः कः धातुः अस्ति यस्मिन् विषये अस्माभिः स्मिङ् पुङ् रञ्जशांसने इत्यनेन विकल्पेन सनः इड् वक्तव्यः वर्तते सः भवति ऋ इति सम्यक् ऋ इति दीर्घ ऋकाररूपः धातुः एषः भवति ऋगतौ एवं खलु इत्यस्यैव अत्र अध्ययनमांसनित्यनेन दीर्घः सति ऋ इति श्रवणं भवति इति भासते पश्यामः आं तर्हि तत्र प्रयोगः अस्ति अरिरिषति इति तदेव व्याख्यातः इति ऋधातोः सनि इति रूपम् इति भावः एवं खलु तर्हि का स्थितिः जायते अर्तुमिच्छति इत्येतस्मिन् अर्थे ऋ स स्मीपुङ् रञ्जशांसनित्यनेन इडागमः ऋ इस
धातोः गुणः सार्वधातुकार्धधातुकयोः अर् इस इदानीम् अजादिः धातुः सम्पन्नः अजादिः यदि सम्पन्नः तर्हि अजादेर्द्वितीयस्य इत्यनेन द्वितीय एकाचसमुदायस्य रिस इत्येतस्य भागः भवति इति भावः तदेव कथयति रिस शब्दस्य इति व्याख्याता कथयति किम् इह रिस शब्दस्य द्वित्वम् एवं कथयति गुणेरपरत्वे अजादेर्द्वितीयस्य रिस् इत्यस्य द्वित्वम् इत्यर्थः रिस् अग्रे कथयति ननु द्विर्वचने चेति गुणनिषेधात् गुणासम्भवात् रिस् इत्यस्य कथं द्वित्वम् इत्यत आह द्विर्वचने चीति न प्रवर्तते इति तत्र मूले उक्तं खलु आदौ उक्तम् इह रिस् शब्दस्य द्वित्वम् इस् इति सनो वयवः कार्यभाग् इति कारिणो निमित्तयोगात् द्विर्वचने चेति न प्रवर्तते कथयति कुदित्यताः कथयति कारिणो निमित्तत्वायोगात् न हि कार्ये निमित्ततया आश्रियते इति निषेधात् इडादेः सनः द्वित्वरूपकारिणः न द्वित्वम् इति भवति एवं खलु अग्रे कथयति ननु इडागमः सन्भक्तः नाम सनः एव अवयवभूतः ततश्च इस् इत्यस्य द्वित्वे समुदायस्य इसः इत्यस्य द्वित्वकारित्वाभावात् द्वित्वनिमित्तत्वम् इत्यतः आह इस् इति मूले उक्तं खलु इस् इति सनो वयवः कार्यभाग् इति कारिणो निमित्तत्वायोगात् द्विर्वचने च न प्रवर्तते मानवः इत्यतः इस् इति नाम इस् इति सनः अवयवः द्वित्वभाग् इति कृत्वा अवयवद्वारा इस इति समुदायस्य कारित्वम् इति भावः खलु कार्यमनुभवन् हि कार्यनिमित्ततया नाश्रीयते न तु अननुभवन्नपि इति योऽयं विचारः अत्र विचारितः तादृशः एव विचारः अत्र क्रियमाणः अस्ति अयम् समीचीनं तर्हि तदेव रिस् इत्यस्य द्वित्वं अत्र भवति ऋ इस् इत्यवस्थायाम् इस् इत्यस्य द्वित्वं भवति अतः तदेव अत्र सा एव शङ्का खलु कृता नाम द्विर्वचनेचि इति निषेधस्य कारणेन द्वित्वस्य कर्तव्यायां ऋ इत्यस्य गुणः कथं वा भवितुमर्हति तत्र तदेव रिस् इत्येतस्य द्वित्वं प्राप्तमस्ति तत्र इस् इत्यत्र सनः अवयवः अपि कार्यभाक्त्वं भजते एवं खलु कः स् इति अपि च इदं कार्यम् अनुभवन् अस्ति अतः कार्यम् अनुभवन् हि कार्ये निमित्ततया नाश्रीयते इति परिभाषाद्वारा इस् इति कार्ये अस्ति अतः तस्य निमित्तत्वं स्वीकर्तुं न शक्यते अतः द्वित्वनिमित्तार्थकः अर्थः अत्र न फलति ततः द्विर्वचने इत्येतस्य प्रवृत्तिरेव न भवति प्रवृत्तिरेव न भवति चेत् गुणनिषेधोऽपि न भवति तर्हि गुणः भवत्येव रिस् इति भवति एवं खलु अतः अरिस् रिस् इस हलादिशेषः अरिरिस इस अरिरिस षत्वे च सति अरिरिषा इति धातुः सम्पन्नः भवति इति अत्र विचारः अयं क्रियमाणः वर्तते वा न वा इति व्याख्यातुः आशयः आसीत् भवतु तर्हि रूपाणि अत्र कथयामः मूलस्थः सिद्धान्तस्तु पठितः एव आं तत्र अरिरिषा ऋगतौ इति धातोः यः सम्पन्नः प्रकृतसूत्रेण च तत्र सनो गन्तव्यः किं सूत्रं स्मिपों रञ्जुषां सनि इत्यनेन इति च सति अरिरिषा सर्वं षत्वादिकं कृत्वा यः धातुः सिद्धः तद्धातोः
रूपाणि अत्र वयम् अधुना वदामः। आदौ तत्र लटि रूपाणि अस्माभिः उच्यन्ते। हरि ओम्। क्षन्तव्यः, मध्ये किञ्चित् व्यवधानं जातमासीत्। आम्, अग्रे तर्हि रूपाणि वदामः। अरिरिष इति धातुः भवति खलु। तर्हि अरिरिषति, अरिरिषतः, अरिरिषन्ति, अरिरिषसि, अरिरिषत्थः, अरिरिषथ, अरिरिषामि, अरिरिषावः, अरिरिषामः, एवं खलु। ततः लिटि, क्री लिटि। अरिरिषाञ्चकार, अरिरिषाञ्चक्रतुः, अरिरिषाञ्चक्रुः, अरिरिषाञ्चकर्थ, अरिरिषाञ्चक्रतुः, अरिरिषाञ्चक्र, अरिरिषाञ्चकार, अरिरिषाञ्चक्रुव, अरिरिषाञ्चक्रिम, एवं खलु। ततः भुविलिटि। अरिरिषां बभूव, अरिरिषां बभूवतुः, अरिरिषां बभूवुः, अरिरिषां बभूविथ, अरिरिषां बभूवथुः, अरिरिषां बभूव, अरिरिषां बभूव, अरिरिषां बभूविव, अरिरिषां बभूविम। असिलिटि। अरिरिषामास, अरिरिषामासतुः, अरिरिषामासुः, अरिरिषामासिथ, अरिरिषामासथुः, अरिरिषामास, अरिरिषामास, अरिरिषामासिव, अरिरिषामासिम। लुटि। अरिरिषिता, अरिरिषितारौ, अरिरिषितारः, अरिरिषितासि, अरिरिषितास्थः, अरिरिषितास्थ, अरिरिषितास्मि, अरिरिषितास्वः, अरिरिषितास्मः। लृटि। अरिरिषिष्यति, अरिरिषिष्यतः, अरिरिषिष्यन्ति, अरिरिषिष्यसि, अरिरिषिष्यत्थः, अरिरिषिष्यथ, अरिरिषिष्यामि, अरिरिषिष्यावः, अरिरिषिष्यामः। लोटि। अरिरिषतु, अरिरिषतात्, अरिरिषताम्, अरिरिषन्तु, अरिरिष, अरिरिषतात्, अरिरिषतम्, अरिरिषत, अरिरिषाणि, अरिरिषाव, अरिरिषाम। ततः तत्र लङ्, तत्र प्रकृते आडजादिनाम् आटश्चेति स्मर्तव्यम्। अतः आरिरिषत्, आरिरिषतम्, आरिरिषत, आरिरिषम्, आरिरिषाव, आरिरिषाम। मध्यमपुरुषे आरिरिषः, आरिरिषः, आरिरिषतम्, आरिरिषत, आरिरिषम्, आरिरिषाव, आरिरिषाम। पुनः वदामि लङि। आरिरिषत्, आरिरिषत्, आरिरिषा, आरिरिषत्ताम्, आरिरिषन्। मध्यमपुरुषे आरिरिषः, आरिरिषतम्, आरिरिषत, आरिरिषम्, आरिरिषाव, आरिरिषाम। ततः विधिलिङि। अरिरिषेत्, अरिरिषेताम्, अरिरिषेयुः, अरिरिषेः, अरिरिषेतम्, अरिरिषेत, अरिरिषेयम्, अरिरिषेव, अरिरिषेम। आशीर्लिङि। अरिरिष्यात्, अरिरिष्यास्ताम्, अरिरिष्यासुः, अरिरिष्याः, अरिरिष्यास्तम्, अरिरिष्यास्त, अरिरिष्यासम्, अरिरिष्यास्व, अरिरिष्यास्म। लुङि। आरिरिषीत्, आरिरिषिष्टाम्, आरिरिषिषुः, आरिरिषिषुः, आरिरिषीः, आरिरिषिष्टम्, आरिरिषिष्ट, आरिरिषिषम्, आरिरिषिष्व, आरिरिषिष्म। लृङि। आरिरिषिष्यत्, आरिरिषिष्यताम्, आरिरिषिष्यन्, आरिरिषिष्यः, आरिरिषिष्यतम्, आरिरिषिष्यत, आरिरिषिष्यम्, आरिरिषिष्याव, आरिरिषिष्याम। इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे इति तु ऋगतौ इति धातोः रूपाणि। स्मिङ् इत्येतस्य उक्तानि अभूवन्, पूङ् इत्येतस्य उक्तानि अभूवन्, ऋ इत्येतस्यापि उक्तानि अभूवन्। अञ्जू इति धातुः अग्रे वर्तते। अञ्जू गतिं मर्क्षणकान्तिगतिषु इति रौदहतिकः धातुः अस्माभिः पूर्वं पठितः। अस्य रूपाणि, अस्य रूपं तत्र मूले प्रदत्तं दृश्यते। अञ्जिजिषति, व्याख्याता कथयति। अञ्जेः सनि इटि नाम प्रकृतसूत्रेण इट् केन यत् पठ्यमानमस्ति स्मिपूं रञ्जुषां सनि। ततः अञ्जेः सनि इटि नन्द्रासंयोगादेति नकारस्य निषेधात् जिस् इत्यस्य द्वित्वम्। ऊदित्वाद् इडुविकल्पे प्राप्ते नित्यमिट्, एवं खलु। अतः इडुविकल्पः अत्र नापेक्षितः इत्येतदर्थं नित्यतया इडुविधानार्थम् अत्र अस्य परिगणनं कृतं वर्तते धातोः। सम्यक्। ततः
आं तर्हि अञ्जिजिषा इति धातुः सिद्धः भवति खलु। अतः प्रकृते रूपाणि वदामः। तत्र लटि अञ्जिजिषति अञ्जिजिषतः अञ्जिजिषन्ति अञ्जिजिषसि अञ्जिजिषथः अञ्जिजिषथ अञ्जिजिषामि अञ्जिजिषावः अञ्जिजिषामः। लिटि अञ्जिजिषाञ्चकार अञ्जिजिषाञ्चक्रतुः अञ्जिजिषाञ्चक्रुः अञ्जिजिषाञ्चकर्थ अञ्जिजिषाञ्चक्रतुः अञ्जिजिषाञ्चक्र अञ्जिजिषाञ्चकार अञ्जिजिषाञ्चकर अञ्जिजिषाञ्चकृव अञ्जिजिषाञ्चकृम। भुविलिटि अञ्जिजिषां बभूव अञ्जिजिषां बभूवतुः अञ्जिजिषां बभूवुः अञ्जिजिषां बभूविथ अञ्जिजिषां बभूवथुः अञ्जिजिषां बभूव अञ्जिजिषां बभूव अञ्जिजिषां बभूविव अञ्जिजिषां बभूविम। असिलिटि अञ्जिजिषामास अञ्जिजिषामासतुः अञ्जिजिषामासुः अञ्जिजिषामासिथ अञ्जिजिषामासथुः अञ्जिजिषामास अञ्जिजिषामास अञ्जिजिषामासिव अञ्जिजिषामासिम। ततः आम् लुटि अञ्जिजिषिता अञ्जिजिषितारौ अञ्जिजिषितारः अञ्जिजिषितासि अञ्जिजिषितास्थः अञ्जिजिषितास्थ अञ्जिजिषितास्मि अञ्जिजिषितास्वः अञ्जिजिषितास्मः। लृटि अञ्जिजिषिष्यति अञ्जिजिषिष्यतः अञ्जिजिषिष्यन्ति अञ्जिजिषिष्यसि अञ्जिजिषिष्यत्थः अञ्जिजिषिष्यथ अञ्जिजिषिष्यामि अञ्जिजिषिष्यावः अञ्जिजिषिष्यामः। लोटि अञ्जिजिषतु अञ्जिजिषतात् अञ्जिजिषताम् अञ्जिजिषन्तु अञ्जिजिषा अञ्जिजिषतात् अञ्जिजिषतम् अञ्जिजिषत अञ्जिजिषाणि अञ्जिजिषाव अञ्जिजिषाम। लङि आर्जादिनमाटश्च आञ्जिजिषत् आञ्जिजिषताम् आञ्जिजिषन् आञ्जिजिषः आञ्जिजिषतम् आञ्जिजिषत आञ्जिजिषम् आञ्जिजिषाव आञ्जिजिषाम। विधिनिङि अञ्जिजिषेत् अञ्जिजिषेतम् अञ्जिजिषेत अञ्जिजिषेः अञ्जिजिषे नैव पुनः वदामि अञ्जिजिषेत् अञ्जिजिषेताम् अञ्जिजिषेयुः अञ्जिजिषेः अञ्जिजिषेतम् अञ्जिजिषेत अञ्जिजिषेयम् अञ्जिजिषेव अञ्जिजिषेम। आशीर्लिङि अञ्जिजिष्यात् अञ्जिजिष्यास्ताम् अञ्जिजिष्यासुः अञ्जिजिष्याः अञ्जिजिष्यास्तम् अञ्जिजिष्यास्त अञ्जिजिष्यासम् अञ्जिजिष्यास्व अञ्जिजिष्यास्म। लुङि अञ्जिजीषीत् नैव आञ्जिजीषीत् आञ्जिजीशिष्टाम् आञ्जिजीशिशुः आञ्जिजीषीः आञ्जिजीशिष्टम् आञ्जिजीशिष्ट आञ्जिजीशिषम् आञ्जिजीशिष्व आञ्जिजीशिष्म। ततः लृङि आञ्जिजीशिष्यत् आञ्जिजीशिष्यताम् आञ्जिजीशिष्यन् आञ्जिजीशिष्यः आञ्जिजीशिष्यतम् आञ्जिजीशिष्यत आञ्जिजीशिष्यम् आञ्जिजीशिष्याव आञ्जिजीशिष्याम। समीचीनं। ततः अग्रे आशिष्यते आशिषिषते आशिषिषते एवं प्रयोगः दृश्यते। तद् अशु अश धातुः स्मीपों रञ्जवशां सनि तस्य उदाहरणमिदं भवति। कथयति व्याख्याता अशुव्याप्तौ इति अश्नात् इति क्रियादिगणे धातुः पठितः खलु भवन्तः स्मरेयुः। अश्नोति इति वा इत्यपि अस्ति वा न वा इति स्मरामि स्वादौ वा इति। अशुव्याप्तौ तु स्वादिस्थः एव। आशा इति धातुः भक्षणार्थः सः क्रियादिस्थः अत्र तु अश्नोति इत्यादीनि रूपाणि भवन्ति। अस्तु व्याख्याता कथयति ऊदित्वाद् इड्विकल्पे प्राप्ते नित्यम् इट् अग्रे कथयति अशभोजन इति क्रियादिस्तु नित्यं सेडेव इति कथयति। अत्र अशभोजन इत्येतस्यापि मूले रूपं दत्तम् अस्ति। उभयोः ग्रहणं भवति अत्र इति भावः एवं खलु। तर्हि तत्र नैव उभयोः सत्यम् उभयोः ग्रहणं कर्तुं शक्यते खलु अविशेषात्। अतः अशिशिषते इति भवति वा न वा। अतः स्वादिस्थस्य एव अत्र वेट्कत्वं प्राप्तं यद्भवति तत् सनिपरतः नित्यतया इड्विधानाय अत्र अयं धातुः पठितः भवति इति भावः। अस्य धातोः आरम्भात् सर्वाणि रूपाणि अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ती च नैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च सन्प्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चदशः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।